धारारायोधनाया पदि सपदि करा लंबभूताः प्रपाते तत्त्वालोकैकदीपास्त्रिदश पतिपुरप्रस्थितौ वीथ्य एव निर्वाणोद्योगियोगि प्रगम निज तनुद्वारि वेत्रायमाणाः त्रायन्तां तीव्रभानोर्दिवस मुख सुखा रश्मयः कल्मषाद्वहा प्राचिप्रागाचरन्त्यो नतिचिरमचले चारुचूडामणित्वं मुञ्चन्त्यो रोचनाम्भः प्रचुरमिव दिशामुच्चकैश्चर्चनाय चाटूत्कैश्चक्रनाम्नां चतुरमविचलैर्लोचनैरर्च्यमानाः चेष्टन्तां चिन्तितानामुचितमचरमाश्चण्डरोचीरुचो वः एकं ज्योतिर्दृशौ द्वे त्रिजगति गदितान्यब्जजास्यैश्चतुर्भिः भूतानां पञ्चमुन्यान्यलमृतुषु तथा षट्सु नानाविधानि युष्माकं तानि सप्त त्रिदश मुनिनुतान्यष्टदिग्भाञ्जिभानोः यान्ति प्राह्णे नवत्वं दश दधतु शिवं दीधितीनां शतानि आवृत्तिभ्रान्तविश्वाश्रममिव दधतः शोषिणः स्वोष्मणेव ग्रीष्मे दावाग्नितप्ता इव रसमसकृद्ये धरित्र्याधयन्ति ते प्रावृष्यात्तपानातिशयरुज इवोद्वान्ततो याहिमर्तौ मार्तण्डस्या प्रचण्डाश्चिरमशुभभिदे भीषवो वो भवन्तु तन्मानादिग्वधूनां समधिकमधुरालोकरम्यामवस्थाम् आरूढप्रौढिलेशोत्कलितकपिलिमालङ्कृतिः केवलैव उज्जृम्भाम्भोजनेत्रद्युतिनिदिनमुखे किञ्चिदुद्भिद्यमाना श्मश्रुश्रेणीव भासां दिशतु दशशती शर्मघर्मत्विषो वः मौलीन्दोर्मैषमोषीद्युतिमिति वृषभाङ्केन यः शङ्किनेव प्रत्यग्रोद्घाटिताम्भोरुहकुहरगुहासुस्थितेनेव धात्रा कृष्णेन ध्वान्तकृष्णस्वतनुपरिभवत्र श्नुने वस्तुतोलम् त्राणायस्तात्तनीयानपि तिमिररिपोः सत्विषामुद्गमो वः विस्तीर्णं व्योमदीर्घाः सपदि दश दिशो व्यस्तवेलाम्भसोऽब्धीन् कुर्वद्भिर्दृश्यनानानगनगरनगाभोगपृथ्वीं च पृथ्वीम् पद्मिन्युच्छ्वास्यते यैरुषसि जगदपि ध्वंसयित्वा तमिस्राम् उस्रा विस्रंसयन्तु द्रुतमनभिमतं ते सहस्रत्विषो वः अस्तव्यस्तत्त्वशून्यो निजरुचिरनिशानश्वरः कर्तुमीशः विश्वं वेश्मेव दीपः प्रतिहततिमिरं यः प्रदेशस्थितोऽपि दिक्कालापेक्षयासौ त्रिभुवनमटतस्तिग्मभानोर्नवाख्यां यातःशातक्रतव्यां दिशि दिशतु शिवं सोर्चिषामुद्गमो वः मागान्म्लानिं मृणाली मृदुरिति दययेवाप्रविष्टो हि लोकम् लोकालोकस्य पार्श्वं प्रतपति न परं यस्तदाख्यार्थमेव ऊर्ध्वं ब्रह्माण्डखण्डस्फुटनभयपरित्यक्तदैर्घ्योद्युसीम्नि स्वेच्छावश्यावकाशावधिरवतु सवस्तापनोरोचिरोघः अश्यामः काल एको न भवति भुवनान्तोऽपि वीतेऽन्धकारे सद्यः प्रालेयपादो न विलयमचलश्चन्द्रमा अप्युपैति बन्धसिद्धाञ्जलीनां न हि कुमुदवनस्यापि यत्रोज्जिहाने तत्प्रातः प्रेक्षणीयं दिशतु दिनपतेर्धामकामाधिकं वः